रत्नसामान्यवद्दधिः उदर्चिषस्ते रङ्गेन्द्र पादावनि बहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् उदर्चिषस्ते रङ्गेन्द्र पादावनि बहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् विदेहि सौरेर्मणिपादुके त्वं विपद्यमाने मयि रश्मिजालैः आसीदताम् अन्तककिङ्कराणां वित्रासनान् वेत्रलताविशेषान् मुकुन्दपादावनिमध्यनाड्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकात् अवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति अमोघवृद्धेर्मणिपादरक्षे मुरद्विषो मूर्तिमदीदया त्वम् रङ्गेशपादावनितावकानां रत्नोपलानां द्युतयः स्फुरन्ति श्रेयःफलानां सुतिवल्लरीणाम् उपग्नशाखा इव निर्व्यफायाः कस्यापि पुंसः कनकाबगायाः पुण्ये सलीलं पुलिने सयाळोः समीपवृत्तिर्मणिपादुके त्वं संवाहयन्तीव पदं करैस्वैः दिदृक्षमाणस्य परं निदानं स्नेहान्विधेयो गदशाविशेषे संवित्प्रदीपं मणिपादरक्षे सन्दुक्षयन्तीव मरीचयस्ते समाधिभाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्तिः स्थानं प्रयातुं तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या भग्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालैः सेवानतानां हृदसेश्वराणां शेषापटिं शेखरसन्निकृष्टाम् भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्तान् उदर्चिषश्चिन्तयतां जनानां चिन्तामणित्वं मणयत्वधीयाः नादस्य धत्ते नदराजकन्या पातुं शुभान् पादनकेन्दुरश्मीन् मणिप्रभाविप्रतिपन्नपक्षां लीलाचकोरीम् इव पादुके त्वाम् जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात् आकृष्य धूरान् मणिरश्मिजालैः अनन्यलक्ष्याणि विलोचनानि रङ्गेशपादावनितावकीनैः पृष्टा गदाचिन्मणिरश्मिभासैः कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कशाभिघातम् रत्नानि रङ्गेश्वरपादरक्षे
तदाश्रितान्यप्रतिघैर्मयूगैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोललक्ष्मी निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविदं प्रतिपद्यमाना शय्यापणेन्द्रमभितो भवती विदत्ते रत्नांशुभिर्यवनिकाम् इव दर्शनीयाम् सत्यत्तदुद्ग्रहदशानमिताकृतीनां सस्तां सुगं निजरुचा मणिपादुके त्वं पद्मासहाय परिवारविलासिनीनां पट्टां सुखैरिव पयोधरम् आवृणोषि देवस्य रङ्गवसते पुरतः प्रवृत्तैः उद्धूतविश्वतिमिरां मणिरश्मिजालैः मन्ये मदीयहृदया यथनप्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्ननिखरां मणिपादुके त्वां रङ्गेश्वरस्य ललितां विपणिं प्रधीमः यत्संश्रयेण भवति स्थिरभक्तिमूल्यं कैवल्यम् अत्र जगतां क्रयविक्रयार्हम् व्यङ्क्तं क्षमं भगवतो जगदीश्वरत्वं वज्राङ्गुशध्वजसरोरुह चक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीत् अनाभरणसुन्दरम् अङ्घ्रिपद्मम् रत्नप्रभा पटलचक्रमनोहरा त्वं पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलम् अकिञ्चन रक्षणार्हम् त्रासात्वयं प्रणमतां धनुजेश्वराणां सङ्केबलूनशिरसाम् अभिमौलिरत्नैः आयोजयत् अनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधारा आस्कन्धनानि विबुधेन्द्रशिखामणीनां त्वाम् आश्रिताम् असुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनाम् पादावनि प्रणयिनां प्रतिपादिदात्तां क्रीडा सरोजमिव शौरिपदं वहन्तीं प्रत्युक्तरत्ननिखरप्रतिपन्नशोभां पश्यामि रोहणगिरे अधिदेवतां त्वाम् यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे धनुभृतां भवती विदत्ते शक्रातिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पतैरभिज्ञाम् रत्नाङ्गुरैरविरला मणिपादरक्षे पाकोन्मुखैर्परिगता पुरुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् निर्धूतमोघतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नतराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थं पादावनि त्वयि निवेशितभावबन्धाः
रत्नोपलप्रकरसम्भव एष दूरात् रङ्गातिराजचरणावनि तावकीनः आत्रापराधपरिकिन्नदीयां प्रजानाम् आश्वासनार्थैव भाति करप्रसारः व्यामुह्यतो विषयिबालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु पादावनि प्रगुणरत्नमयूकजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रां नीवीम् अवैमि भवतीं निगमान्तवाचाम् रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठां गदां भुवनभावनतां तदाना पादावनि प्रचुररत्नशिला निबद्धा संसारसन्तरणसेतुरचिप्रजानाम् दिवि षण्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिवि रङ्गपतेर्महोत्सवार्थं वितता वन्दन मालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसाम् इव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविदे निविश्य लक्ष्म्याः परिपुष्यसि रत्नधामपि स्वैः अनसूयेव मनोज्ञम् अङ्गरागम् तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरम् अंशुकं मनोज्ञं जरतं सुखवत्सुखेन देहं कृतिनः केशव पादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषम् आत्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् निजरत्नकराञ्चलैर्मदीयान् अपराधान् अवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोर्पय पादुके स्वयं माम् रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविकङ्कहारिणि वागुरेव विदता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणप्रभाकरैः पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नमाम् अधिशयितफणीश्वरस्य सौरेखे स्वयम् अधिरूढपदोपदानपार्श्वा मणिवलयजुषाकरेण मन्दं विशसि पदावनि पादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य झन्तोः ततो गोग्रज्वलनं त्वत्प्रकाशैः यतो नाढ्या मध्यमया विनिर्यन् गतिं विन्देत् तत्केशवपादरक्षे अशिथिलपरिणत्ता रश्मिजालैर्मणीनां दुरतिकमदमं न पारम् आरोपयन्ति
कमलनयनमाद्यं कर्णधारं तदाना भवसि भवपयोदे पादुके पोतपात्री मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्यां हरति चरणरक्षे भक्तिभासावरुद्धं हृदयहरिणयूदं प्राणिनां रङ्गनाथः परिचितपदमूला पादुके रङ्गिणत्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तदापि भवति वृषम् अधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनाम् कल्पश्रेणी दिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके दादृशेन ध्यानालोकैस्तव मणिगणैर्वासगेहप्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्दोश्चरणकमल द्वन्द्वसेवावलेपात् आरूढायां त्वयि मगभुजाम् आनतान् मौलिभागान् तेषां चूडामणिभिरनघैर्तावकानां मणीनां केशाकेशी प्रभवति मितस्त्रासले सोज्जितानाम् तत्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुके न तु पुनर्हस्तैस्पृशन् आकुलैः दूरोत्सिक्तधुराढ्यजिह्मकपिल द्वापालगोपानल ज्वालामित्र कठोरवेत्रलतिका दत्तार्तचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषी प्रतियत्नरत्ननिकर ज्योतिश्चटम् उत्फटा तन्मन्ये तत् अनन्यसूरिपरिषन् मध्ये निवेशायनः दादृग्वासरसो बिभेत्तुम् अचिरात् अस्माकम् अन्धं तमः सलीलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौदानष्टौ जनयसि तदा निर्भरमिळन् मणिच्छाया माया घनकटितकेतुव्यतिकरान् महार्कैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदाम् अम्ब भवति मुकुन्देन त्रातुं पदकमलमूले विनिहितां निरापाधां मन्ये नितिम् अनघवाचां निरवधिम् तापत्रयं निरुन्धे पचति कषायान् विशोषयति भङ्गम् तेजस्त्रिदयमिदं ते सङ्गे रङ्गेन्द्रपादुके तेजः तापत्रयं निरुन्धे पचति कषायान् विशोषयति भङ्गम् तेजस्त्रिदयमिदं ते सङ्गे रङ्गेन्द्रपादुके तेजः इति श्रीरङ्गनाथपादुकासहस्रे रत्नसामान्यभत्तति पञ्चदशी।